सर्वेभ्यः नमस्काराः। अद्यतनीयकक्षायाः आरम्भं कुर्मः। योगेन चित्तस्य पदेन वाचां माहिरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्रालिरानतोऽस्मि। कर्म यन्न बन्धाय साविद्याय विमुक्तये अपरं कर्म विद्यान्याशिल्पनैपुणम् ततः परं मातृश्रीः अनुवर्तिष्यति। श्री गुरुभ्यो नमः। सर्वेभ्यः नमस्काराः। यः यद्दस्माभिः पठितं तत्र प्रश्नाः सन्ति वा अथवा पूर्वत्र नावगतमित्यंशः वर्तते चेत् वक्तुं शक्नुवन्ति एकवारम्। वयम् ऊहः इति चिन्तनं कृतवन्तः। एवं तत्र ऊहः इति रूपं दृश्यते, भाषायां वयम् ऊहा इति रूपं प्रयोगं कुर्मः। तयोः मध्ये भेदः अस्ति वा? नास्ति, भेदः नास्ति, उभयमपि समानमेव। ऊहः ऊहा उभयम्। तर्हि तत्र ऊहः इति यत् रूपं शास्त्रे दृश्यते तस्य किमपि विशेषं विशेष आवश्यकता अस्ति वा तथा न? नास्ति नास्ति, ऊहः इति यः लोके अस्माभिः प्रयुज्यते खलु, वयं तु ऊहा इति प्रयोगं कुर्मः, स्त्रीलिङ्गरूपम् इति चिन्तयामि। एवम् एवम् अत्र पुल्लिङ्गरूपं दृश्यते। एवम् तदेव किमर्थं पुल्लिङ्गरूपं स्वीकृत्य शास्त्रे वर्णनम् इति प्रश्नः। कुतः इत्युक्तौ पुल्लिङ्गे एव इति वा? वस्तुतः तत्र ऊहा इति यदस्माभिः प्रयुज्यते प्रायः सः शब्दः नास्ति इति मन्ये। ऊहः इति अकारान्त पुल्लिङ्गशब्दः एव वर्तते। साधुशब्दः ऊहः इत्येव। ऊहा इति अस्माभिः दुष्टं प्रयुज्यते इति मन्ये। परन्तु कोशमध्ये तु ऊहा इति स्त्रीलिङ्गरूपमेव दत्तम्। एवं वा? पुल्लिङ्गे रूपं नास्ति वा? नैव अस्ति, पुंलिङ्गे अस्ति, पुंलिङ्गे अस्ति भगिनि, पुंलिङ्गे अपि अस्ति, अपि च स्त्रीलिङ्गे अपि अस्ति। तर्हि अकारान्तः पुल्लिङ्गशब्दः ऊहः इत्यस्य तर्कः इत्यर्थः। हरि ओम्। ऊहा गेस् इति सम्यक् भगिनि, अन्यथा तु इन्फरेन्स् अस्ति। ऊह इति शब्दस्य अर्थः इन्फरेन्स् अस्ति। एवम्, ऊहा इत्यस्य संशयः इत्यर्थः। ऊहः इत्यस्य एकवारम् अहं वदामि। इन्फरेन्स् भगिनि, इन्फरेन्स् अथवा कन्क्लूजन्, एक्सामिनेशन्, डेलिबरेशन्। इति ऊहः इत्यस्य वा ऊहा इत्यस्य वा? ऊह इत्यस्य, ऊहा इत्यस्य गेस् इति अस्ति, गेस्। ऊह इत्यस्य इन्फरेन्स्, कन्क्लूजन्, एक्सामिनेशन्, डेलिबरेशन् तथा अस्ति। अतः प्रायः लिङ्गशब्दः प्रयुक्तः स्यात् भाष्यकारैः। उभयमपि अस्ति सम्यक्। ऊहः इत्येव सम्यक् इति नास्ति, ऊहा इत्यपि अस्ति, ऊहः इत्यपि अस्ति। डेफिनेशन् इत्युक्तौ यः अर्थः अभीप्सितः आसीत् सः अर्थः ऊहः इत्यनेन प्राप्यते इति कृत्वा सः शब्दः अत्र प्रयुक्तः। महोदय अवगतं वा? आं स्पष्टं, धन्यवादः। अस्तु, धन्यवादाः भगिनी।
हरि ओम्। महोदय श्रूयते? धन्यवादाः। श्रूयते सर। महोदय, हा, भवती धन्यवादः। यः प्राक् शब्द उक्तवती, शब्दः पूर्वम् इत्यस्मिन् अर्थे प्रयुक्तः अत्र इति। तत्र षष्ठी विभक्ति अस्ति, किन्तु अहं संस्कृतं पठामि, तत्र कारक उपपद विभक्त्यां पञ्चमी विभक्ति प्रयोग कर्तव्यम् इति उक्तवन्तः। वैसा है तो कथं षष्ठी विभक्ति भवति? प्रश्नः न अवगतः भगिनी। प्राक्, यः प्राक् हा, प्राक् भवती उक्तवती, एवमेवं प्राक् शब्दः प्रश्न आसीत्। तत्र षष्ठी विभक्ति अस्ति। वाक्यं वदतु, वाक्यं किम् आसीत् अत्र? अहं श्वः वदिष्यामि। न न न, अत्र भाष्ये किं वाक्यमस्ति? तथैव अहं श्वः रेकार्डिङ्ग् दृष्ट्वा श्वः वदिष्यामि। अस्तु अस्तु, सम्यक्। अन्ये प्रश्नाः? अत्र तत्र पुनः कति प्रयोजनानि यदि वाक्यम् अस्ति किल महोदय, तस्मात् अनन्तरम् अत्र ऊहाः यत् दृश्यते किल, अन्यत् अनन्तरं प्रयोजनानि इति उक्तं, तर्हि प्रयोजनम् इति उक्तम्, एकवचनमेव उक्तं, परन्तु तस्मात् पूर्वं तु प्रयोजनानि पञ्च प्रयोजनानि उक्ताः। उक्तानि। तर्हि किमर्थम् अत्र प्रयोजनानि किमर्थं न प्रयुज्यते? रक्षोहागम लघ्वसन्देहाः अत्र इदानीं प्रश्नानुरूपम् उत्तरं खलु दातव्यम्। आम्, अस्तु अस्तु अस्तु। प्रश्नः कथमस्ति? कानि प्रयोजनानि इति अस्ति, तर्हि एतानि प्रयोजनानि इति वक्तव्यं किल? न न न न न, प्रश्नः कथमस्ति? कानि कानि इत्यस्ति वा? एकवारं प्रश्नं। आदौ तु कानि पुनः शब्दानुशासनस्य प्रयोजनानि इति पृष्टम्। अनन्तरं वाक्यं किमस्ति? रक्षोहागम लघ्वसन्देहाः प्रयोजनानि इति कथं न दत्तं? कस्य प्रयोजनम् इत्युक्तौ शब्दानुशासनस्य प्रयोजनम् इति। अस्तु, इदानीं तत्र शब्दानुशासनस्य प्रयोजनानि कानि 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 पुनः शब्दानुशासनस्य प्रयोजनानि? रक्षोहागमलघ्वसन्देहाः शब्दानुशासनस्य प्रयोजनानि इति वक्तव्ये, प्रयोजनम् इति कुतः उक्तम् इति वा? आम् आम् महोदय। अत्र शब्दानुशासनस्य प्रयोजनम् इत्यत्र अन्वयः। अस्तु अस्तु, रक्षोहागमलघ्वसन्देहाः शब्दानुशासनस्य प्रयोजनम् इति। अस्तु, धन्यवादः। आम्। अन्ये प्रश्नाः? हरि ओम्। अग्रे गच्छामः, तर्हि अग्रे पठामः। आम्, पठामः। लघ्वर्थम् अध्येयं व्याकरणम् इति अस्माभिः एतावत्पर्यन्तं ह्यः दृष्टमासीत्। अद्य तावत् असन्देहार्थञ्च अध्येयं व्याकरणम् इति अन्तिमं शब्दानुशासनस्य यानि प्रयोजनानि, तेषु अन्तिमं प्रयोजनम् उच्यते असन्देहार्थम् अध्येयं व्याकरणम् इति। असन्देहः इत्युक्तौ सन्देहस्य अभावः, न सन्देहः, असन्देहः। अत्र
नञः अभावः अर्थः सन्देहस्य अभावः न सन्देहः इत्युक्तौ सन्देहस्य अभावः इत्यर्थः सन्देहः मा इत्यध्येयं व्याकरणम् इति कुत्र तर्हि सन्देहः भवति इति चेत् तत्र स्थूलाचासौ पृशति च तत्र स्थूलपृशतीमाग्निवारुणीम् अनड्वाहीमालभेत इति वेदवाक्यं वर्तते वैदिकं वाक्यमिदं तत्र स्थूलपृशति इति पदं पदे समासः दृश्यते समासः दृश्यते इत्यस्मात् कः समासः अत्र स्यात् इति सन्देहः स्यात् उभयथा अत्र समासः भवितुम् अर्हति एकः तावत् स्थूलाचासौ पृशति च स्थूलपृशति इति कर्मधारयः समासः तत्पुरुषान्तर्गतः कर्मधारयः समासः भवितुम् अर्हति अन्यथा स्थूलानि वा पृशन्ति यस्याः सा स्थूलपृशति इति बहुव्रीहिसमासो वा भवितुम् अर्हति उभयोर्मध्ये कः समासः अत्र युक्तः इति सन्देहः स्यात् तस्मात् ईदृशः सन्देहः मा भूदित्यध्येयं व्याकरणम् इत्युच्यते तर्हि अत्र कः समासः वैयाकरणः कथं ज्ञातुं शक्नोति इति चेत् स्वरं दृष्ट्वा अत्र कः समासः भवितुम् अर्हति इति निर्णयः भवितुम् अर्हति निर्णयः वैयाकरणेन कर्तुं शक्नोति वैयाकरणः तथा निर्णयं कर्तुं शक्नोति यदि तत्र पूर्वपदप्रकृतिस्वरः स्यात् तर्हि बहुव्रीहौ प्रकृत्या पूर्वपदम् इति एकं सूत्रं वर्तते तेन सूत्रेण यत्र यत्र बहुव्रीहिसमासः विधीयते तत्र पूर्वपदस्य प्रकृतिस्वरः विधीयते प्रकृतिस्वरः इत्युक्तौ पूर्वं यः स्वरः आसीत् सः एव भवति इत्यर्थः यदि कर्मधारयसमासः स्यात् तर्हि समासस्य इत्यनेन अन्तोदात्तस्वरः विधीयते यदि तत्र अन्तोदात्तस्वरः दृश्यते तर्हि वैयाकरणः निश्चयं करोति अत्र कर्मधारयः समासः इति यदि पूर्वपदप्रकृतिस्वरः वर्तते तर्हि निश्चयं करोति सः अत्र बहुव्रीहिः समासः इति एवं यः वैयाकरणः तस्मै तु सन्देहः नैव भवति यतः तेन स्वरं दृष्ट्वा सः अत्र कः समासः इति निर्णयं कर्तुं शक्नोति यः वैयाकरणेनैव एवं वैयाकरणेनैव निर्णयं कर्तुं शक्नोति इत्यस्मात् असन्देहार्थम् अध्येयं व्याकरणम् इत्युच्यते अत्र सन्देहस्य अभावः इति मया उक्तम् अत्र अभावः कीदृशः अभावः विवक्षितः प्रागभावो वा प्रध्वंसाभावो वा इति प्रागभावः इत्युक्तौ संशयः प्राक् नैव आसीत् प्रध्वंसाभावः इत्युक्तौ संशयः उत्पन्नः उत्पद्य नष्टः इत्यर्थः उभयोर्मध्ये किमत्र विवक्षितम् इत्युक्तौ प्रागभावः विवक्षितः यतः यः वैयाकरणः तस्मै यदि संशयः एव न भवति तर्हि कथं प्रध्वंसाभावः भवितुमर्हति अतः अत्र प्रागभावः विवक्षितः इत्युक्तौ वैयाकरणाय संशयः एव न भवति तस्मात् असन्देहार्थम् अध्येयं व्याकरणम् इत्युच्यते अवगतम् हरि ओम् आम् तत्र यत् वेदवाक्यमस्ति हाँ तत्र कथं पठनीयं भागं स्थूलपृशतीम् आग्निवारुणीम् अनड्वाहीम् आलभेत इति ज्ञातं वा महोदय स्वरसहितपाठः मूले एव द्रष्टव्यः कुत्र वेदे इदं वाक्यं वर्तते इति दृष्ट्वा स्वरसहितपाठः अपेक्षितः चेत् तत्रैव द्रष्टव्यं प्रकृते यत्र विभागः कथमित्युक्तौ स्थूलपृशतीम् आग्निवारुणीम् अनड्वाहीम् आलभेत इति अवगतं वा महोदय किं स्वरसहितपाठः अपेक्षितो वा न स्वरपाठः न सामान्यतः पठनं इदानीम् अवगतं वा आम् आम् स्पष्टं पुनः तत्र स्थूलपृशतीम् इति यत् पदम् अस्ति स्थूलपृशति
तत्र को अर्थः भगिनि? अत्र अस्तु। समासचिन्तनं क्रियते, हा। विग्रहवाक्यद्वयमस्ति। पृशति इत्युक्तौ चिह्नः इत्यर्थः। इत्युक्तौ धेनुषु धेनवः भवन्ति खलु, धेनुषु कदाचित् मुखे चिह्नः भवति खलु, प्रायः तस्य पृशति इत्युच्यते इति भाति। तादृशीं स्थूलपृशतिं यागः क्रियमाणः, यागे गौः कीदृशी भवेत् इत्युक्तौ स्थूलपृशती, आग्निवारुणी, अनड्वाही ईदृशी भवेत् गौः इत्यर्थः। अवगतम्? तर्हि अग्रिमपदद्वयस्य अर्थमपि अपेक्ष्यते एतस्य वाक्यस्य बोधनाय। सत्यं सत्यम् अपेक्षितम्। अनड्वाही इत्युक्तौ कौ एव, कोशे तु कौ एव इति, कौ धेनु। गौः इत्यस्ति वा अनड्वाही आम्, इति? सत्यं सत्यं सत्यम्। एकवारम् अहं विचार्य वदामि वा महोदय, अग्रिमपदद्वयस्य अर्थः कः इति? आम् आम् आम्। अत्र तु शरीरे इत्युक्तौ मुखे, धेनोः मुखे एका बिन्दुरूपेण किञ्चित् भवति खलु, कदाचित् श्वेत सर्वत्र न भवति, कासुचित् गोषु भवति खलु, सः अत्र विवक्षितः स्थूलपृशति शब्देन। मातृश्री अत्र वारुणी पुनः आग्ने इति शब्देन अग्नि पुनः वरुणः ये देवते विवक्षिते। इत्युक्तौ अत्र आचार्य अग्निवारुणी अग्नि पुनः वारुणी इत्यनयोः देवतयोः यदा अर्थात् घृतोत्सेक अथवा कदाचित् अस्माभिः स्वाहाकारः दीयते तदानीं स्थूलपृशतीम् अनड्वाहीम् आग्नेयीं वरुणीम् इति आलभेत इति अन्वयः। अग्निसम्बद्धां वरुणसम्बद्धाम् आग्नेयसम्बद्धां स्थूलपृशतीम् अनड्वाहीम् आलभेत इत्यन्वयः। अनड्वाही इत्युक्तौ अनड्वाही इत्यस्य अनड्वान् इत्यस्य किमुच्यते वृषभः इत्यर्थः। तस्य स्त्रीलिङ्गरूपम् अनड्वाहीम् इति द्वितीया भवति। द्वितीयविभक्ति इत्येवम् अनड्वाहीम् इति भवति। महोदय अत्र तर्हि आचार्य एवं स्यात्, अनड्वाही इत्युक्तौ गौः, सा गौः कथं स्यात् इत्युक्तौ स्थूलपृशति एवं स्थूलपृशति आग्नीं वारुणीम् आलभेत स्वीकुर्यात् इत्यर्थः यज्ञकरणकाले। अत्र पृशति इत्यस्य यस्याः गोः शरीरस्य उपरि बिन्दुरूपचिह्नानि भवन्ति। आम् एवं मुखे अथवा मुखे अथवा शरीरेषु बिन्दुरूपेण ये चिह्नाः भवन्ति ते अत्र विवक्षिताः पृशति इत्यनेन शब्देन। सम्यक् महोदय, हरि ओम्। आम्, श्रूयते भगिनि। अवगतं वा? स्पष्टमिति भाति। एकवारं पुनः श्रुत्वा चिन्तनं कृत्वा इतोपि स्पष्टं भवति। एकवारं तर्हि अन्ते अर्थं वदामि। अनड्वाही इत्युक्तौ गोः तत्र विशेषणानि उक्तानि। कथं स्यात् सा गौः, यज्ञकाले प्रयुज्यमाना गौः कथं स्यात्, अनड्वाही कथं स्यात् इत्युक्तौ स्थूलपृशति इत्युक्तौ बिन्दवः शरीरे बिन्दवः स्युः, स्थूलाः बिन्दवः स्युः, तादृशी आग्निवारुणीम्, अग्निसम्बद्धां वरुणसम्बद्धां स्थूलपृशतीं गाम् आलभेत इत्यर्थः। अवगतम्? आम् आम्, स्पष्टम्। असन्देहार्थं च अध्येयं व्याकरणं, याज्ञिकाः पठन्ति स्थूलपृशतीम् आग्निवारुणीम् अनड्वाहीम् आलभेत इति।
तस्यां सन्देहः, तत्र स्थूलपृशति इति विषये सन्देहः। स्थूला च असौ पृशति च, स्थूलानि वा पृशन्ति यस्याः सा स्थूलपृशति इति। तां नवैयाकरणः स्वरतः अध्यवस्यति इत्युक्तौ स्थूलपृशतीं स्वरतः अध्यवस्यति इत्युक्तौ ज्ञातुं शक्नोति, न ज्ञातुं शक्नोति इत्यर्थः। यदि स्वरत्वं ततः बहुव्रीहिः, अथ अन्तोदात्तत्वं ततस्तत्पुरुषः इति यः वैयाकरणः सः एव ज्ञातुं शक्नोति, अवैयाकरणस्तु न, तस्मात् अध्येयं व्याकरणम् इत्युच्यते। प्रदीपः असन्देहार्थम् इति सन्देहस्य प्रागभावः द्रष्टव्यः, न तु प्रध्वंसाभावः। न हि वैयाकरणस्य संशयः उत्पद्य विनश्यति, इतरस्यैव तदुत्पादात्। यः वैयाकरणः तस्मै संशयः एव न उत्पद्यते, सः दृष्ट्वा एव ज्ञातुं शक्नोति इति कृत्वा अत्र सन्देहस्य प्रागभावः विवक्षितः, न तु प्रध्वंसाभावः इति। पूर्वपदप्रकृतिस्वरात् बहुव्रीह्यर्थावसायः इत्यर्थः। प्रकृते स्थूलपृशति इत्यत्र निश्चयः कः इत्युक्तौ पूर्वपदप्रकृतिस्वरः अत्र मन्त्रे दृश्यते इत्यस्मात् बहुव्रीहिरेव अत्र समासः इति निश्चयं करोति यः वैयाकरणः सः इत्यर्थः। अवगतम्? तत्र अवसाय नाम किम्? अवसायः इत्युक्तौ समाप्तिः इत्यर्थः। अध्यवस्यति, अत्र अध्यवस्यति इत्यस्य निश्चयं करोति इत्यर्थः। अवसायः इत्यस्य अन्त्यम् इत्यर्थः, परन्तु अधि उपसर्गः यदा मेल्यते तदा तु अत्र जानाति सः इत्यर्थः। एवं जानाति सः, निश्चयं करोति इत्यर्थः। अवगतम्? अधिगच्छति, अध्यवस्यति इति पदं तु तत्र भाष्ये दृश्यते, परन्तु प्रतिपकारः यत् अवसाय इति किं पूर्वपदप्रकृतिस्वरात् बहुव्रीहि इत्यर्थ अवसाय इत्यर्थः। तत्र यत् अवसाय इति अस्ति तस्य को अर्थः? अवसायः अत्र समापयति, बहुव्रीहि इति निश्चयं कृत्वा समापयति इत्यर्थः। स्पष्टम्। अवसायः इत्यस्य अन्त्यम् इत्येव अर्थः, अवसानम्। स्पष्टम्? शदव्यविशरणगति इति धातुना उत्पन्नोऽयं शब्दः, अवसाय इत्यस्य अन्तम् इत्यर्थः भवितुमर्हति। एवम्। अग्रे गच्छामः। इदानीम् एतावत्पर्यन्तं व्याकरणाध्ययनस्य साक्षात् प्रयोजनं शब्दानुशासनं, शब्दानुशासनस्य प्रयोजनानि तावत् रक्ष ऊह आगम लघु असन्देहाः इति पञ्चप्रयोजनानि। तत् पुनः आनुषङ्गिकप्रयोजनानि उच्यन्ते। केचन इत्युक्तौ प्रधानप्रयोजनानि इति न, आनुषङ्गिकप्रयोजनानि सन्ति, तानि इतः परम् उच्यन्ते। अत्र इमानि च भूयः शब्दानुशासनस्य प्रयोजनानि। भूयः इत्युक्तौ पुनः इत्यर्थः। इमानि पुनः शब्दानुशासनस्य प्रयोजनानि कानि इति इतः परं प्रत्येकम् उच्यन्ते। तत्र ते सुराः, दुष्टः शब्दः, यदधीतं, यस्तु प्रयुङ्क्ते, अविद्वांसः, विभक्तिं कुर्वन्ति, यो इमां, चत्वारि, उतत्वः, सक्तुमिव, सारस्वतीं, दशम्यां पुत्रस्य, सुदेवो असि वरुण इत्येतानि आनुषङ्गिकप्रयोजनानि। एतानि प्रयोजनानि इतः परं प्रत्येकम् उच्यन्ते।
प्रदीपकारैः उक्तं मुख्यानि प्रयोजनानि प्रदर्श्य आनुषङ्गिकानि प्रयोजनानि दर्शयति इमानि च इति भूयः इति पुनः इत्यर्थः पुनरित्यर्थः आनुषङ्गिकत्वञ्च एतेषां वर्गद्वयोपादानम् इत्युक्तौ आनुषङ्गिकत्वम् येषां कथम् अवगम्यते इत्युक्तौ पुनः विभज्य उक्तम् इत्यस्मात् आनुषङ्गिकत्वम् येषां प्रयोजनानाम् आनुषङ्गिकत्वम् इत्यवगम्यते इत्यर्थः। तत्र प्रथमं ते सुराः इति आनुषङ्गिकप्रयोजनेषु प्रथमं वर्तते ते सुराः इति। तत्र पश्यामः, तत्र देवताः ते सुराः ते सुराः हेलयो इति कुर्वन्तः पराबभूवुः इति किञ्चित् वाक्यम्। युद्धे असुराः पराजयं प्राप्तवन्तः। कुतः पराजयं प्राप्तवन्तः इत्युक्तौ हेलयो इति वदन्तः पराजयं प्राप्तवन्तः। अत्र हेलयो इति यः प्रयोगः तैः कृतः सः प्रयोगः दुष्टः प्रयोगः। सः प्रयोगः दुष्टः इत्यस्मात् ते पराजयं प्राप्तवन्तः इति। तस्मात् इत्युक्तौ तस्मात् दुष्टशब्दः न प्रयोक्तव्यः इत्युच्यते। कुतः दुष्टशब्दप्रयोगेण किं भवति इत्युक्तौ पराजयः प्राप्यते। दुष्टशब्दप्रयोगेण यथा असुराः पराजयं प्राप्तवन्तः तद्वत् पराजयं प्राप्नुमः इत्येतदर्थं पराजयं न प्राप्नुमः इत्येतदर्थम् अध्येयं व्याकरणम् इत्युच्यते। तत्र ब्राह्मणः यः वर्तते तेन तु न म्लेच्छितवै नापभाषितवै म्लेच्छोह वा एषः यदपशब्दः इति निन्दापरम् एकं वाक्यं वर्तते। यदि अपशब्दप्रयोगः क्रियते तर्हि म्लेच्छाः भवेम, म्लेच्छाः मा भूम इत्यस्मात् अध्येयं व्याकरणम् इत्युच्यते। तदेव उक्तं तस्मात् ब्राह्मणेन न म्लेच्छितवै नापभाषितवै म्लेच्छोह वा एष यदपशब्दः। यदि अपशब्दप्रयोगं कुर्मः वयं तर्हि म्लेच्छाः भवेम। म्लेच्छः इति निन्दापरं वाक्यं। तादृश म्लेच्छाः मा भूम इत्यध्येयं व्याकरणम् इत्युच्यते। तत्र प्रदीपकारैः तर्हि हेलयो इति प्रयोगः यः कृतः असुरैः तस्य प्रयोगस्य अपशब्दत्वं कथम् इति विवरणं कुर्वन्ति। तत्र हेलयो इत्यत्र हे इति शब्दस्य प्रयोगः कृतः। हे शब्दस्य प्रयोगः कृतः इति कृत्वा तत्र हे है प्रयोगे हैहयोः इति एकं सूत्रं वर्तते। तत् सूत्रं किं वदति इत्युक्तौ हे है इत्यनयोः शब्दयोः प्रयोगे प्लुतः विधीयते अपि च प्रकृतिभावश्च विधीयते। प्लुतप्रगृह्या अचिनित्यम् इत्यनेन। तस्मात् अत्र तावत् तैः हेलयो इत्यत्र यः यद्वाक्यं प्रयुक्तं तत्र प्लुतः अपि न कृतः प्रकृतिभावोऽपि न कृतः इति कृत्वा सः तस्य शब्दस्य अपशब्दत्वं हेलयो इत्यस्य। अपि च सर्वस्य द्वे इति एकं सूत्रं वर्तते। तेन सूत्रेण पदस्य द्वित्वं विधीयते। सर्वस्य द्वे इत्यनेन सूत्रेण हे है प्रयोगे सर्वस्य द्वे इति एकं सूत्रं वर्तते। तत् सूत्रं किं वदति इत्युक्तौ न श्रूयते सम्यक्। हरि ओम्, इदानीं श्रूयते वा? इदानीं श्रूयते। तत्र सर्वस्य द्वे इति
सूत्रं वर्तते तेन सूत्रेण तावत् पदस्य द्वित्वं विधीयते सर्वस्य पदस्य द्वित्वं विधीयते प्रकृते तावत् हे अलयः इति एकं पदं पदस्यैव द्वित्वं कृतमिति कृत्वा अत्र दोषः सर्वस्य द्वे इत्यनेन पदस्य द्वित्वे कर्तव्ये अत्र वाक्यस्यैव द्वित्वं कृतमिति कृत्वा अयं प्रयोगः दुष्टः प्रयोगः असुरैः कृतः अपि च हे अरयः इति रत्वे वक्तव्ये हे अलयः इति लत्वं पठन्ति तस्मात् लत्वं यत् पठितं तद् सोऽपि अपशब्दः एवं दोषत्रयमत्र वर्तते एकं तावत् हे है प्रयोगे है हयोः इत्युक्तत्वात् प्लुतः प्रकृतिभावश्च स्यात् तन्न कृतम् अपि च वाक्यस्य द्वित्वं कृतं पदस्य द्वित्वे कर्तव्ये वाक्यस्य द्वित्वं कृतम् इति कृत्वा अयम् अपशब्दः अपि च अन्तिमं हे अरयः इति वक्तव्ये हे अलयः इति लत्वम् उक्तवन्तः इति तृतीयः दोषः एवं दोषत्रयमत्र वर्तते इति कृत्वा अयम् अपशब्दः यदि अपशब्दप्रयोगं यदि कुर्मः तर्हि म्लेच्छाः भवेम एवं म्लेच्छाः मा भूम इत्यध्येयं व्याकरणम् इत्युच्यते पठामि ते सुराः हे अलयो इति कुर्वन्तः परा बभूवुः तस्माद् ब्राह्मणेन न म्लेच्छितवै नापभाषितवै म्लेच्छाः वा एष अपशब्दः म्लेच्छाः मा भूम इत्यध्येयं व्याकरणम् इति ते सुराः इति आनुषङ्गिकं प्रयोजनम् इदम् तत्र प्रदीपः ते सुराः हे अलयः इति निन्दार्थवादेन न म्लेच्छितवै इति म्लेच्छनं निषिध्यते तत्र केचिदाहुः हे है प्रयोगे है हयोः इति प्लुते प्रकृतिभावे च कर्तव्ये तदकरणं म्लेच्छनं पदद्विर्वचने कार्ये वाक्यद्विर्वचनं लत्वञ्च म्लेच्छनम् इत्यपरे इति केचित् किं वदन्ति इत्युक्तौ हे है प्रयोगे इत्यनेन सूत्रेण प्लुतः प्रकृतिभावः न कृतः तत् म्लेच्छनं सः अत्र अपशब्दप्रयोगः इति अन्ये केचित् किं वदन्ति इत्युक्तौ सर्वस्य द्वे इत्यनेन पदस्य द्वित्वे कर्तव्ये अत्र वाक्यस्य द्वित्वं कृतं तद् म्लेच्छनम् अथवा रत्वे कर्तव्ये लत्वं कृतं तन्म्लेच्छनम् इति नम्लेच्छितवै इत्यस्य पर्यायः तत्र नम्लेच्छितवै नापभाषितवै इत्यत्र नापभाषितवै इत्यस्य कः अर्थः इत्युक्तौ नम्लेच्छितवै इत्यस्य पर्यायपदं इतोप्येकं पदं नापभाषितवै इति तत्र नम्लेच्छितवै नापभाषितवै इत्यत्र कः प्रत्ययः इत्युक्तौ तवै इति प्रत्ययः कृत्यर्थे तवैकेन् कृत्यर्थे तवैकेन् केन्यत्वनः इति एकं सूत्रं वर्तते तेन सूत्रेण अत्र तवै इति प्रत्ययः विधीयते तस्मात् कृत्यर्थे तवैकेन् केन्यत्वनः इति सूत्रं तेन सूत्रेण प्रकृते तवै इति प्रत्ययः विधीयते म्लेच्छनम् इत्यत्र तावत् कर्मण्यर्थे घञ्प्रत्ययः विहितः इति प्रदीपकारः वक्ति कृत्यर्थे तवै प्रत्ययः म्लेच्छ इति कर्मणि घञ्प्रत्ययः तत्र इत्यर्थः स्पष्टं वा एवं म्लेच्छाः मा भूम इत्यध्येयं व्याकरणम् इति आनुषङ्गिकं प्रयोजनं व्याकरणाध्ययनस्य प्रथमम् उक्तम् अन्यानि प्रयोजनानि श्वः पश्यामः अवगतं वा प्रश्नाः सन्ति वा आं महोदय इदं पङ्क्त्यर्थः अवगतः खलु मुख्यप्रयोजनानि आनुषङ्गिकप्रयोजनानि इति द्वे हा हा विभागः कृतः सम्यक् सत्यम्
हा प्रश्नः अद्य वयं मुख्य प्रयोजनानि पठितवन्तः। मुख्यप्रयोजनानि पठितवन्तः। अद्य आनुषङ्गिकप्रयोजनेषु प्रथमम् आनुषङ्गिकप्रयोजनं दृष्टवन्तः। रक्षा रक्षा ऊहा असन्देहः आगम लघु असन्देहः इति पञ्चप्रयोजनानि मुख्यप्रयोजनानि। आम्। इतः परम् आनुषङ्गिकप्रयोजनानि ते सुराः इति इत्यारब्धम्। ते सुराः इत्यादयः आनुषङ्गिकप्रयोजनानि इत्यादीनि आनुषङ्गिकप्रयोजनानि। तत्र प्रथमं ते सुराः इति तद् दृष्टम्। प्रश्नः प्रायः अद्य सर्वेभ्यः अवगतः पाठः इति भावयामः। अत्र अद्यतनीय कक्षायाः समाप्तिं कुर्मः। मङ्गलश्लोकपुरस्सरम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। तत्कर्म यन्नाबन्धा सा विद्याया विमुक्तये आयासाया परं कर्म विद्यान्याशिल्पनैपुणम्। सर्वेभ्यः धन्यवादाः। राम राम च। धन्यवादः। धन्यवादः। धन्यवादः।